यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा यदा पृथक् भावम् एकस्थम् अनुपश्यति ततः एव च विस्तारम् ब्रह्म सम्पद्यते तदा यदा भूतपृथग्भावम् यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारम् तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा ब्रह्म सम्पद्यते तदा यदा भूतपृथग्भावमेकस्थमनुपश्यति यदा भूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा

यद एव च विस्तारम् ब्रह्म सम्पद्यते तदा